श्रीगणपति अथर्वशीर्ष। हरिः ओम। नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं कल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि, अवतुं माम् अवज्ञानम्, अवश्रोतारम् अवदातारम्, अवधातारम् अवानोचानमवशिष्यम्, अवपश्चातात् अवपुरस्तात्, अवचोत्तरातात्, अवदक्षिणातात्, अवचोर्ध्वातात्, अवधरातात्। सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वमानन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते, सर्वं जगदिदं त्वत्तिष्ठति, सर्वं जगदिदं त्वयि लयमिष्यति, सर्वं जगदिदं त्वयि वृद्ध्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं कालत्रयातीतः, त्वं देहत्रयातीतः, त्वं मूलाधारस्थोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वं योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरों। गणादिपूर्वमुच्चार्य वर्णादि तदन्तरम् अनुस्वारः परतरः, अर्धेन्दुलसितं तारेण रुद्धम्, एतत्त्वमनुस्वरूपम्। गकारः पूर्वरूपम्, अकारो मध्यं रूपम्, अनुस्वारश्चान्त्यरूपम्, बिन्दुरुत्तररूपम्। नादः सन्धानं संहिता सन्धिः, शेषा गणेशविद्या गणकऋषिः, निचृद्गायत्री छन्दः। श्रीमहागणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि, तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशङ्कुशधारिणम्, अभयं वरदं हस्ते बिभ्राणं मूषकध्वजम्, रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं, रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं, भक्तानुकम्पिनं देवं जगत्कारणं जीवत्यम्। आविर्भूतं च सृष्टयादौ प्रकृतेः पुरुषात् परम्, एवं ध्यायते यो नित्यं सो योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः। प्रथमपतये नमस्ते अस्तु, लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय, श्रीवरदमूर्तये नमो नमः। एतदथर्वशिरो योधीते, स ब्रह्मभूयाय कल्पते, स सर्वविघ्नैर्न बाध्यते, स सर्वतः सुखमेधिते,
स पञ्चमहापातकोपपातकात् प्रमुच्यते सायमधियानो दिवस्कृतं पापं नाशयति प्रातर्धियानो रात्रिकृतं पापं नाशयति सायं प्रातः युञ्जानो अपापो भवति धर्मार्थकाममोक्षं च विन्दति इदमथर्वशीर्षं शिष्याय न देयं यो यदि मोहादास्यति स पापीयान भवति सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साधयेत् अनेन गणपतिं विखिञ्चति स वाग्मी भवति चतुर्थ्यामनशं जपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्मादाचरणं विद्यात् न बिभेति कदाचनेति यो दुर्वाङ्कुरेर्यजति स विश्रवणोपमो भवति यो लाजिर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति इह साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते अष्टो ब्राह्मणान् समयग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यगृहे महानद्यां प्रतिमा सन्निधो वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महापापात् प्रमुच्यते महादोषात् प्रमुच्यते स सर्वविद् भवति स सर्वविद् भवति य एवं वेद ॐ भद्रं कर्णेभिरिति शान्तिः शान्तिः शान्तिः।